श्री पार्थसारथे सूनुना देशिक दासेन रचितं श्री आपमाना रंगनाथाष्टकम्। श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि। अमरीकैक्य राज्येषु नवयार्कं वरं स्मृतं आपमानेति विख्याता राज्येस्मिन् नगरीवरा। रमापो विलसन्त्यत्र रङ्गश्रीवाहकाः सदा रमापमाना क्षेत्रस्थो भासते रङ्गभूपतिः। रमापां चलनं यद्वत् अटलान्तिकसम्मुखम् तद्वद्रमापमानाय मार्गे गच्छन्ति साधवः। कावेरीं रङ्गभूमिं च चोळदेशं तथैव च न त्यजन्नपि रङ्गेशः कथञ्चित् प्राप्तवानिह। शेषशय्यासनं भद्रं पूर्वमेव सुकल्पितं विमाने प्रणवाकारे सुन्दरे रङ्गमन्दिरे। दिशि पूर्वे गता दृष्टिः किञ्चिदूर्ध्वं महात्मनः। आकाशदर्पणे मेघे दृश्यते किं विभीषणः। वेदान्तदेशिकयतेः नारायणमुनेरपि अनुग्रहादिह प्राप्तौ श्रीरङ्गदिव्यदम्पती। षठकोपमुखैः श्रीवन् षठकोपैः सुसेवितौ श्रीरङ्गनाथचरणौ प्रपद्ये शरणं सदा। रमातीर्थविभोः पादपङ्कजेऽर्पितमष्टकम् यः पठेत् तस्य सिद्धिः स्यात् सर्वकार्येषु सर्वदा। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।